ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र विसर्गसन्धिप्रकरणं पठन्तः स्मः। अस्य विसर्गसन्धिप्रकरणस्य अस्माकं क्रमे पञ्चमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पञ्चमे पाठे अस्माभिः तत्र इदुतुपधस्य च प्रत्ययस्य इत्यस्मिन् सूत्रे एकादेशशास्त्रनिमित्तकस्य नशत्वं कस्कादिषु भ्रातुष्पुत्र इति शब्दपाठात् इति तत्र वार्तिकं यत् पठितं तस्य वार्तिकस्य व्याख्याने कृतः विचारः दृष्टः। तत्र विशिष्टाः केचन विचाराः, नाम तत्र पूर्वान्तवद्भावे कर्तव्ये षत्वस्य असिद्धत्वात् तत्र अन्तवत्वप्रवृत्तिः न भवति, अतः पूर्वान्तवद्भाव एव न लभ्यते इति कृत्वा तत्र पूर्वान्तवद्भावाभावत्वात् तत्र विसर्गस्य तत्र अप्रत्ययावयवत्वं न भवति, प्रत्ययावयवत्वमेव भवति इति कृत्वा इणः तत्र इदुतुपदस्य च प्रत्ययस्य इत्यस्य प्रवृत्तिः न भवति इति तत्र यद् पूर्वपक्षिणा आक्षिप्तं तस्य समाधानं कृतं। तथा न भवति भोः। तत्र पूर्वत्रासिद्धेन स्थानिवत् इत्युक्त्या तद् इतरादेशानां त्रिपाद्यामपि प्रवृत्तेः तत्र अभ्यनुज्ञानं भवति। अर्थात् तस्य नाम पूर्वत्रासिद्धेन स्थानिवत् नाम स्थानिवद्भावम् अतिरिच्य ये अन्ये आदेशाः सन्ति, तदेव एतादृश एकादेशाः ये सन्ति तत्सन्दर्भे तत्र पूर्वान्तवद्भावः तु त्रिपाद्यामपि प्रवर्तते एव, तस्य निषेधः न भवति इति। स्थानिवद्भावस्य एव तत्र निषेधः उच्यते इति। अतः पूर्वान्तवद्भावः प्रकृते भवत्येव, अन्ते विसर्गः यः अत्र लभ्यते सः अप्रत्ययस्थः एव भवति। अतः मातुः कृपा इत्यत्र विसर्गस्य तत्र षत्वं प्राप्नोति। तस्य प्राप्तेः वारणाय तत्र एकादेशनिमित्तकस्य विसर्गस्य षत्वं न भवति इति सिद्धान्तः कस्कादिगणे भ्रातुष्पुत्रः इति शब्दपाठसामर्थ्यात् अस्माभिः ग्राह्यः। सः एव सिद्धान्तः न्याय्यः इति तत्र प्रतिपादितम्। ततश्च एतावतः तत्र विवरणस्य पठनानन्तरं एकादेशनिमित्तकस्य शास्त्रस्य नशत्वं भवति इति व्याख्यात्र उक्तं। तस्य शब्दैः अपि अस्माभिः इदं वार्तिकम् अवगतं। भ्रातुष्पुत्रपाठसामर्थ्यात् इत्यादि सर्वं तत्र मूले व्याख्याग्रन्थे अस्माभिः दृष्टं। मूलस्य च स्पष्टीकरणं दार्ढ्येन कृतम्। एते तु व्याख्यागताः विचाराः एकादेशशास्त्रनिमित्तकस्य इत्यादिवार्तिकस्य आसन्। यद्यपि सरलतया अस्माभिः आदौ एव इदं वार्तिकं भवतां पुरतः उपस्थापितम् आसीत्, व्याख्यायां बहवः विचाराः सद्यः एव अवगताः भवेयुः इति अपेक्षितं नास्ति। यतः तत्र बहवः विचाराः अग्रे पठनीयाः वर्तन्ते, तेषां पठनानन्तरं कदाचित् तत्रत्याः विचाराः पूर्णतया स्पष्टतां यान्ति भवतु नाम। ततः परम् अस्माभिः वार्तिकं पठितं मुहुसः प्रतिषेधः। मुहुस् इत्यस्य यः विसर्गः तस्य विसर्गस्य षत्वस्य प्रतिषेधः भवति इति। एवं खलु तत्र यत् षत्वं प्राप्तं भवति इदुतुपधस्य इत्यनेन तस्य निषेधः अत्र उच्यते। मुहुः काम इति वा अथवा तत्र पक्षे
जिह्वामूलीयं वा मुहुः काम इति भवति इति पठितं। तदनन्तरं सूत्रं पठितं तिरसोऽन्यतरस्य। तिरस् इत्यस्य यः विसर्गः, तिरस् इति अव्ययं, तस्य विसर्गस्य सकारादेशः विकल्पेन भवति कवर्गे पवर्गे वा परतः। अतः तिरस्कर्ता तिरःकर्ता इति रूपद्वयं तत्र सिद्ध्यति इत्यर्थः। एवं किल। ततश्च अग्रे सूत्रमस्माभिः आरब्धं द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति। सूत्रस्य विशेषेण तत्र अस्माभिः अर्थः अवगतः। यतः अस्य सूत्रस्य अवगमनाय कः कृत्वोऽर्थः इति अवगमनम् आदौ अपेक्षितं भवति। स च कृत्वोऽर्थः सङ्ख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसूचिति सूत्रस्य अवगमनं विना अशक्यः अवगन्तुम्। अतः तस्य सूत्रस्य अस्माभिः यथासम्भवं यथामति यथा प्रयासम् अत्र अवगमनं कृतं ज्ञातं च। को नाम कृत्वोऽर्थः, कश्च प्रत्ययः तस्मिन् अर्थे, अथवा कस्कः प्रत्ययः तस्मिन् अर्थे विधीयते। कस्कः इति प्रयोगः पठितः खलु तस्य विनियोगं कुर्वन्नस्मि, भवन्तः अवगच्छेयुः इति भाति। कस्कः प्रत्ययः, कः प्रत्ययः तत्र पठितः इति चेत् कृत्वसुच् इति एकः प्रत्ययः पठितः, अपरः सुच्। पञ्चन् इति सङ्ख्यावाचकेभ्यः शब्देभ्यः अग्रे पञ्चन् इति सङ्ख्यावाचकः अपि मेलनीयः। ततः आरभ्य तत्र कृत्वसुच् प्रत्ययः भवति तत्र क्रियाभ्यावृत्तिगणने गम्ये, नाम तादृश अर्थे स्वीकारे इति। ततः परं तत्र 2, 3, 4 इति आभ्यः सङ्ख्याभ्यस्तु सुच् भवति। सः सुच् कृत्वसुचः अपवादः, कृत्वसुचं प्रबाध्य प्रवर्तते इति। तर्हि जिज्ञासा स्यात् अधुना भवताम्, एकशब्दात् किम् इति चेत् एकशब्दात् न तु सुच् भवति न च कृत्वसुच् भवति। तत्र एकशब्दस्य स्थाने एव कश्चन आदेशः भवति। सः आदेशः भवति एकस्य सकृच्चा। एतेन सूत्रेण सकृत् इति आदेशः क्रियते। अतः कथयामः सकृत् को अर्थः एकवारम्, असकृत् अर्थात् बहुवारं, न एकवारं, न सकृत् असकृत् इति प्रयोगः क्रियते खलु अस्माभिः अव्ययत्वेन सकृत् इति। अतः एषा व्यवस्था एतेषां विषये वर्तते। विशेषतया तु तद्धितेषु अग्रे पठिष्यते, तद्धितेषु वयं स्फुटीकरिष्यामः। सद्यस्तु एतावत् तत्र अस्माभिः पठनीयम्। समीचीनम्। अत्र ज्ञातव्यं सूत्रस्य अर्थस्य स्पष्टीकरणाय सम्यक्। तर्हि गतपाठे अस्माभिः केवलः कृत्वोऽर्थः ज्ञातः, कृत्वोऽर्थे च सुच् प्रत्ययः भवति इति ज्ञातं। 2 अर्थात् वारद्वयं, 3 अर्थात् वारत्रयं, 4 अर्थात् वारचतुष्टयम् इति अर्थाः तत्र ज्ञाताः। इदानीम् अस्माभिः अग्रिमे पाठे अग्रे पठनीयं वर्तते। सूत्रार्थं द्रक्ष्यामः, ततः उदाहरणेषु प्रवेक्ष्यामः, ततः विशिष्टाः ये सन्ति अत्र उक्ताः सिद्धान्ताः तेषां सिद्धान्तानां चर्चां करिष्यामः। समीचीनम्। एवञ्च गतपाठस्य अन्ते पङ्क्तिः आसीत् व्याख्यायाः, तत्र वर्तमानानां 2, 3, 4 इति शब्दानां विसर्गस्य इत्यन्वयः। एवं रीत्या इतः अग्रे अस्माभिः अधुना पठ्यते। एवञ्च विसर्गसन्धिप्रकरणस्यास्य 6ठः पाठः अधुना तत्र भवति आरब्धः। समीचीनम्। अस्तु, किं कथयति अग्रे व्याख्यातारं पश्यन्तु। तदाह नाम एतावत् सर्वम् आलोच्य अनुवर्तनादिकं सर्वं वीक्ष्य आह कथयति। किं कथयति पश्यन्तु। कृत्वोऽर्थ इत्यादिना मूले पश्यन्तु। कृत्वोऽर्थे विद्यमानानाम् येषां विसर्गस्य षकारो वा स्यात् कुप्वोः इति। एवं खलु। कृत्वोऽर्थे विद्यमानानां येषां केषां 2, 3, 4
अत्र च विसर्गः कथं कथं लब्धो भवति इति मया उक्तमेव खलु। द्विशब्दात् सुच् प्रत्ययः, तस्य स अवशिष्यते, द्विस्। सस्य ऋत्वविसर्गे सति द्विः। यद्यपि सुप्रत्ययः अपि उत्पन्नः भवति द्विस् इत्यस्मात् सु इति, परन्तु तस्य लोपः भवति। हल्ङ्याभ्यो दीर्घात् सुतिस् पृक्तं हल् इति अग्रे सूत्रं पठिष्यते, तेन लोपः भवति। समीचीनं। त्रि इत्यस्मात् सुच्, सुचः स् अवशिष्यते, त्रि स विसर्गः त्रिः। चतुर् इत्यस्मात् सुच्, तस्य स अवशिष्यते, संयोगान्तलोपः इत्यनेन तस्य लोपः एव भवति, अतः चतुर् तस्य विसर्गः भवति चतुः। अतः अत्र कृत्वोऽर्थे विहितः वर्तते सुच्, अतः कृत्वोऽर्थे एभ्यः शब्देभ्यः सुच् विहितः वर्तते इति कृत्वा सुजन्ताः एते भवन्ति शब्दाः। सुजन्ताः सन्ति इति कृत्वा कृत्वोऽर्थाः अपि एते नाम कृत्वोऽर्थः अपि एषु वर्तते, कृत्वोऽर्थे एते प्रयुक्ताः वर्तन्ते। कृत्वोऽर्थश्च कः, सः अस्माभिः सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसूचि इत्यनेन सूत्रेण ज्ञात एव। एवं किल। ततः अग्रे सूत्रार्थं पश्यन्तु, पुनः तत्र अवधानं कुर्वन्तु। कृत्वोऽर्थे वर्तमानानाम् येषाम्, अर्थात् द्विस्, द्विः, त्रिः, चतुः एतेषां यः विसर्गः, तस्य विसर्गस्य षकारः भवति, परन्तु विकल्पेन वा भवति, अन्यतरस्याम् इति गृहीतं खलु, तिरसोऽन्यतरस्याम् इत्यस्मात्। अतः कुप्वोः नाम कवर्गे पवर्गे च परतः इति। कवर्गः कवर्गस्थः वर्णः अथवा पवर्गस्थो वा वर्णः यदा परतो भवति तदा। समीचीनम्। इति सूत्रार्थः अस्माभिः यत्नेन ज्ञातः। अधुना अग्रे तत्र उदाहरणं दुष्करो, एकैकस्य उदाहरणं दास्यति। तत्र नाम मूले तु एकमेव प्रदत्तं, वयं सर्वानपि द्रक्ष्यामः, व्याख्याता तत्र कथयिष्यति। दुष्करोति, द्विः करोति कथयति। द्वित्रिचतुर्भ्यः सुच् इति एकं सूत्रं वर्तते, सुच् विधायकं। प्रकृते अस्माभिः किं सूत्रं पठ्यमानं वर्तते, द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रं प्रकृते पठ्यमानं वर्तते। अग्रे द्वित्रिचतुर्भ्यः सुच् इति पठिष्यते, तत्र नाम सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच्, ततः तत्रैव इदं पठ्यते। नाम कृत्वसुचः अपवादः सुच् इति कृत्वोऽर्थे एव भवति, सः सिद्धिः उक्ता एव उच्यते अग्रे। तर्हि द्विः करोति षत्वं केन, द्विस्त्रिश्चतुरिति कृत्वोऽर्थे विकल्पेन षत्वं। दुष्करोति, दुष्कुरु, दुष्कारय, दुष्कर्म करोति, अर्थात् कर्म द्विः करोति। एतादृशाः प्रयोगाः प्रयोक्तुं शक्यन्ते। कवर्गः परतः अपेक्षितः, तावदेव। दुष्खनति अर्थात् वारद्वयं खननं करोति। दुष्खादति, वारद्वयं खादति इत्यर्थः। एवं खलु। ततः तत्र अग्रे कथयति, ततः पूर्वं तत्र विकल्पपक्षे नाम यस्मिन् पक्षे इदं षत्पुन्न भवति तत्र किं, तत्र कः प्रयोगः, द्विः करोति इत्येव प्रयोगः तत्र। अग्रे कथयति इत्यादि, तत्र कथयति व्याख्याता आदिना, अर्थात् इत्यादि इत्यत्र आदि इति शब्दः प्रयुक्तः, तेन अन्यानि अपि रूपाणि अस्माभिः बोध्यानि। अन्यानि तानि कानि रूपाणि इति चेत् तदेव त्रिष्करोति त्रिः करोति, चतुष्करोति चतुः करोति इति, तदेव अग्रे त्रिष्करोति चतुष्करोति इति गृह्यते इत्यर्थः। परन्तु पक्षे तत्रैव विसर्गयुक्तं रूपमपि बोध्यं, तत्रापि अवधानं कार्यम् इति कथयति अग्रे। सर्वत्र विसर्गस्य प्रत्ययावयवत्वात् इदुदुबधस्य इति अप्राप्ते विभाषेयम्
इदुदुपधस्य इति अप्राप्ते सति कुतः प्रत्ययः अस्ति खलु कः सः सुच् इदुदुपधस्य च अप्रत्ययस्य तेन तु अप्रत्ययस्य एव विसर्गस्य षत्वं क्रियते प्रकृते तु प्रत्ययस्य विसर्गः लब्धः एषः अतः प्रकृते तेन षत्वं न प्राप्नोति अतः अप्राप्तविभाषा एषा का द्विस्त्रिश्चतुरिति कृत्वोऽर्थे समीचीनम् अप्राप्तविभाषा च नवेति विभाषा इत्यत्र अस्माभिः पठिता सा च अधुना इतोपि स्फुटतया भवद्भिः अवगम्यमाना वर्तते सम्यक् भवतु ततः अग्रे उच्यते षत्वाभावे कुप्वोः इति जिह्वामूलीयविसर्गौ इति तत् उक्तमेव नाम द्विः करोति त्रिः करोति चतुः करोति अथवा द्विः करोति त्रिः करोति चतुः करोति इति जिह्वामूलीययुक्तानि रूपाणि अपि भवन्ति इत्यर्थः समीचीनम् अग्रे कथयति कृत्वोऽर्थे यो विसर्गः इति तु न व्याख्यातम् सूत्रस्य अर्थः कथं कृतः पश्यन्तु कृत्वोऽर्थे वर्तमानानाम् येषां विसर्गस्य इति उक्तं परन्तु कृत्वोऽर्थे यः विसर्गः एवं रीत्या विग्रहः न कृतः कृत्वोऽर्थे यः विसर्गः तस्य इति अर्थे कृत्वोऽर्थे विद्यमानानां येषां विसर्गस्य इति अर्थे च अस्ति कश्चन भेदः तर्हि कृत्वोऽर्थे यः विसर्गः तस्य अर्थात् षत्वादिकं षत्वं विकल्पेन षत्वम् इति यदि व्याख्यायेत तर्हि किं स्यात् तर्हि तत्र अग्रे कथयति तथा सति चतुष्करोति इत्यत्र अव्याप्तेः इति न चतुष्करोति इत्यत्र तु प्राप्तिरेव न स्यात् कुतः पश्यन्तु चतुर् इति रेफान्तः सः शब्दः एवं खलु तस्मात् प्रत्ययः कः सुच् प्रत्ययः तस्य किम् अवशिष्यते स् तस्य संयोगान्तलोपः क्रियते खलु सत्यं तर्हि अनन्तरं विसर्गः कस्य क्रियते रेफस्य सः रेफः कस्य सः तु चतुरिति शब्दस्य न तु प्रत्ययस्य सकाशात् लब्धस्य रेफस्य प्रकृते प्रत्ययस्य यः स् अवशिष्यते तस्यैव खलु ऋत्वं तस्यैव च रेफस्य विसर्गः खलु तर्हि यदि कृतोऽर्थे यः विसर्गः इति यदि व्याख्यायेत् इति व्याख्यानं यदि क्रियेत तर्हि चतुर् इत्यत्र तु प्रत्ययस्य विसर्गः न भवति सः इति कृत्वा तत्र अव्याप्तिः भविष्यति लक्षणस्य अर्थात् सूत्रस्य प्रवृत्तिः न भविष्यति अपेक्षिता च सा प्रवृत्तिः अतः एतादृश अव्याप्तिदोषवारणाय कृत्वोऽर्थे अर्थात् कृत्वोऽर्थे वर्तमानानां येषां विसर्गस्य चतुर् इत्यत्र सुच् लुप्तश्चेदपि तत्र तस्य अर्थः तु तिष्ठत्येव प्रत्ययलोपे प्रत्ययलक्षणं सम्यक् तदेव व्याख्याता कथयति अग्रे चतुष्शब्दे सुचः संयोगान्तलोपेन विसर्गस्य तत्र प्रातिपदिकावयवत्वात् इति नाम तत्र यः विसर्गः तस्य सः विसर्गः प्रातिपदिकस्य अवयवरूपः न तु प्रत्ययस्य लुप्ते प्रत्यये तस्य अर्थस्तु तत्र तिष्ठत्येव अतः कृत्वोऽर्थः तत्र वर्तते एव इत्यर्थः समीचीनं ततः अग्रे किं कथयति चेत् पृच्छति मूले पश्यन्तु किं व्याख्याता तत्र इङ्गितं करोति चतुष्कपाल इति इत्युक्त्वा मूले पश्यन्तु कृत्वोऽर्थे किं कृत्वोऽर्थे इति यदि नोच्येत द्विस्त्रिश्चतुरिति तावदेव उच्येत तर्हि यत्र कृत्वोऽर्थः नास्ति तत्रापि द्विः त्रिः चतुर् इति
एतेषां शब्दानां यः विसर्गः अथवा द्विः त्रिः चतुः एतेषां शब्दानां विसर्गस्य तत्र षत्वं यदस्ति तद् विकल्पेन प्राप्तं स्यात्, विकल्पः नापेक्षितः। अतः कृत्वोऽर्थे एव इदं षत्वं। यत्र तु कृत्वोऽर्थः नास्ति तत्र तु नित्यतयैव षत्वम् इति वक्ष्यते, व्याख्यात्रा विवरणे वक्ष्यते। पश्यामः किं कथयति, पश्यन्तु। चतुष्कपालः इत्यस्य रूपसिद्धिम् आदौ कथयति, तत्र किञ्चित् अवधानं कर्तव्यं भवति अस्य प्रत्युदाहरणस्य अथवा अस्य दलप्रयोजनस्य अवगमनाय। तत्र कथयति, चतुर्षु कपालेषु संस्कृतः पुरोडाशः इत्यर्थे संस्कृतं भक्षाः इत्यणि अणि विवक्षिते तद्धितार्थोत्तरपदसमाहारे च इति समासः। नाम चतुष्कपालः इति रूपं साधनीयम् अस्ति। तस्य अर्थः कः? चतुर्षु कपालेषु, कपालं नाम पुराकाले मृत्तिकया निर्मितं पात्रम् अथवा निर्मितः पात्रविशेषः यः अग्नौ स्थाप्यते स्म, अधिशयनेन तत्र विद्यमानः पदार्थः पाकं तत्र पक्वतां गच्छति स्म, तस्य परिष्कारः भवति स्म पाकक्रियया। अतः चतुर्षु कपालेषु संस्कृतः पुरोडाशः। पुरोडाशो नाम यज्ञेषु समर्प्यमाणः कश्चन पदार्थविशेषः इत्यर्थे। नाम अस्मिन् अर्थे संस्कृतं भक्षाः इत्यनेन सूत्रेण अणप्रत्ययः विधीयते। अतः तत्र उच्यते इति अणि विवक्ष्यते। नाम अणप्रत्ययः तत्र विवक्षितः भवति, एवं खलु। तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः। इदं सूत्रम् अग्रे समासप्रकरणे पठिष्यते, तेन समासो भवति। अतः का स्थितिः? लौकिकविग्रहः कथं? चतुर्षु कपालेषु संस्कृतः इति लौकिकविग्रहः। अलौकिकविग्रहः कथं? चतुर् सुप् कपाल सुप् इत्येवम् अलौकिकविग्रहः भवति। ततः प्रातिपदिकसंज्ञा सुब्लुक्, चतुर् कपाल इति अवशिष्यते। संस्कृतं भक्षाः इत्यस्मिन् अर्थे अणप्रत्ययः अपि आगच्छति। चतुर् कपाल अण् तत्र कथयति, द्विगोर्लुग्नपत्ये इति अणोलुक्। नाम संस्कृतं भक्षाः इत्यस्मिन् अर्थे, संस्कृतं भक्षाः इत्यस्य सरलतया अर्थं कथयामि। नाम यस्य परिष्कारः क्रियते यस्य पदार्थस्य, सः च पदार्थः भक्षणपरः यदि भवति, तादृशे अर्थे गम्यमाने अणप्रत्ययः भवति। स च प्रत्ययः तद्धितप्रत्ययः भवति, तस्य लुक् भवति। केन? द्विगोर्लुग्नपत्ये। तदिदं सूत्रं तद्धितप्रकरणे अस्माभिः पठिष्यते। समीचीनम्। उच्यते इत्यणो लुक्, नाम अणः लुक् भवति। किमवशिष्टं? चतुर् कपाल, रेफस्य विसर्गः, चतुः कपाल। समीचीनं। चतुः कपाल इत्यत्र कथयति, अत्र चतुःशब्दस्य कृत्वोऽर्थे अवृत्तेः न तद्विसर्गस्य षत्वविकल्पः। एवं खलु। प्रकृते चतुर् इति यः शब्दः वर्तते तस्मात् लब्धः यः विसर्गः वर्तते, एवं खलु। सः विसर्गः कस्माच्चित् कृत्वोऽर्थे विद्यमानात् प्रत्ययात् न लब्धः वर्तते, अथवा कस्यचित् कृत्वोऽर्थे विद्यमानस्य प्रत्ययस्य सकाशात् न लब्धः वर्तते। अस्माभिः कश्चन कृत्वोऽर्थः प्रत्ययः अत्र कृतः वा प्रक्रियायां भवद्भिः दृष्टो वा न खलु। कृत्वसूचना अस्ति, सुजपि नास्ति, एकस्य सकृत् इति प्रसङ्गोऽपि नास्ति। अत्र तु
तद्धितार्थः विवक्षितः, सोऽपि चतुर्षु कपालेषु इति समस्तपदात् तद्धितप्रत्ययः भवति। संस्कृतं भक्षाः इति अर्थे विवक्षिते, स च अर्थः न तत्र कृत्वोऽर्थः। अतः प्रकृते च्यतुः इत्यस्य यः विसर्गः, तस्य विसर्गस्य षत्वविकल्पः भवितुं नार्हति द्विस्त्रिश्चतुरिति कृत्वोऽर्थे। कुतः? कृत्वोऽर्थ एव अत्र नास्ति इति कृत्वा। एवं खलु? आम्, यदि तु सूत्रे कृत्वोऽर्थे इति नोच्येत, द्विस्त्रिश्चतुरिति इत्येतावदेव उच्येत, तर्हि तु तत्र षत्वविकल्पः सेत्स्यति। षत्वविकल्पः नेष्टः। इष्टं केवलं षत्वमेव, केवलं षत्वमेव, पक्षे विसर्गः अत्र नापेक्षितः। अतः प्रकृते कृत्वोऽर्थः नास्ति इति कृत्वा द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इत्यस्य सूत्रस्य प्रवृत्तिः अपि न भवति इति कथयति अग्रे व्याख्याता। किन्तु इदुतुपधस्य इति नित्यमेव षत्वम्, इदुतुपधस्य च प्रत्ययस्य इत्यनेन नित्यतयैव अत्र षत्वं भवति इति। एवं खलु? अतः चतुष्कपाल सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चतुष्कपालः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततश्च मूले प्रत्युदाहरणस्थः विचारः एतावानेव, सः विचारः सम्पन्नः। इदानीं व्याख्यायां तत् मूले प्रत्युदाहरणं चर्चितं, तत् प्रत्युदाहरणसम्बद्धः एव कश्चन विशिष्टः विचारः अग्रे उच्यमानः वर्तते। समीचीनं। सः श्रोतव्यः, तत्र अवधानं कर्तव्यं। नापि अवगतं भविष्यति तर्हि प्रत्युदाहरणविचारः अवगतश्चेत् पर्याप्तम्। तर्हि किं कथयति? पूर्वपक्षः स्थाप्यते तत्र। ननु इत्यतः पश्यन्तु। ननु तत्र प्रत्यय अवयवभिन्नस्य इति व्याख्याने, एवं खलु? अस्माभिः इदुतुपधस्य च प्रत्ययस्य इत्यत्र अप्रत्ययस्य इत्यस्य कः अर्थः कृतः आसीत् भवन्तः स्मरेयुः? प्रत्ययभिन्नस्य इति अर्थः कृतः आसीत्, एवं किल? नैव प्रत्ययावयवभिन्नस्य इति अर्थः कृतः आसीत्। प्रत्ययभिन्नस्य विसर्गस्य इति अर्थे कृते तु कः दोषः उपस्थितः भवति इत्यपि अस्माभिः तत्र दृष्टमेव। अतः तत् स्मारयन्नस्ति। नाम तत्र कः अर्थः स्वीकृतः? नाम प्रत्ययावयवभिन्नस्य इति व्याख्याने चतेरुरन् इति औणादिकप्रत्यय अवयवत्वात् विसर्गस्य कथम् इह इदुतुपधस्य इति नित्यं षत्वम्? पूर्वपक्षी आक्षिपति। एतत् सरलतया कथयामि, निश्चयेन अवगन्तुं शक्यते, क्लेशो नास्ति। भोः, चतुर् इति शब्दः तस्मात् यः लब्धः विसर्गः, चतुर् इत्यस्मिन् शब्दे यः रेफः, तस्य रेफस्य स्थाने खलु भवता विसर्गः कृतः, वा न वा? सः विसर्गः अपि प्रत्ययस्य एव अवयवरूपः वर्तते। प्रत्ययावयवभिन्नत्वं तस्य नास्ति। प्रत्ययावयवभूतः एव सः विसर्गः। कुतः? तत्र प्रकृते औणादिकः प्रत्ययः वर्तते उरन्। कस्मात्? चत् इति धातोः। चत् इति धातुः, कः धातुः? चत्। चत् धातोः उरन् इति प्रत्ययः क्रियते। किम् अवशिष्यते? चत उरन्, चतुरन्।
उरन् इत्यस्मिन् प्रत्यये नकारस्य इतसंज्ञा भवति। रेफात् परतः यः अकारः सः उच्चारणार्थः। वस्तुतः तस्य किम् अवशिष्यते? उर् इत्येव अवशिष्यते। उरन् इत्यस्य अनुबन्धलोपादिकं विधाय उर् इति अवशिष्यते। अतः चत् उर्, चतुर् इति खलु मूलशब्दः सिद्ध्यति प्रकृते। अतः औणादिकः प्रत्ययः अस्माकं सविधे अस्ति एव, औणादिसूत्रमेव वर्तते चच्चतेरुरन् इति। अतः प्रकृते यः विसर्गः अस्ति सः विसर्गः प्रत्ययावयवरूपः एव अस्ति, प्रत्ययावयवभिन्नः नास्ति। अतः कथं वा प्रकृते इदुतुपधस्य च प्रत्ययस्य इत्यनेन षत्वं भवता उच्यते। तेन अत्र षत्वं न भवति खलु, अत्र तु तर्हि विसर्गेण एव स्थातव्यं वा न वा? कथयति अग्रे, अतः तत्र प्रत्ययभिन्नस्य इत्येव व्याख्यानम् उचितम्। एवं खलु? नाम तत्र क्व अप्रत्ययस्य इत्यस्य व्याख्यानं प्रत्ययभिन्नस्य इत्येव उचितम् इति कथयति वा न वा? पूर्वं किं साधितं? पूर्वम् नाम इदुद्बुधस्य इत्यस्य व्याख्याने किमुक्तं? प्रत्ययावयवभिन्नस्य इत्युक्तं। प्रकृते अधुना किं प्रतिपाद्यमानमस्ति? पूर्वपक्षिणः समाधानार्थं प्रत्ययभिन्नस्य इति, नाम इति व्याख्यानं तत्र उचितं। तथा चेत् किं? तर्हि कथयति अग्रे, एवञ्च चतुःशब्दविसर्गस्य प्रत्ययत्वाभावात्, नाम तस्य यः विसर्गः अस्ति सः किं प्रत्ययः अस्ति वा? न, सः तु प्रत्ययस्य एकदेशः वर्तते। प्रत्ययः कः? तत्र प्रत्ययस्तु उर् अस्ति। अतः तस्य प्रत्ययत्वाभावात् इदुदुपधस्य इति नित्यं षत्वं निर्बाधं भविष्यति इति चेत् नैष दोषः। नाम इदुदुपधस्य च प्रत्ययस्य इत्यनेन नित्यतया यत् षत्वं विधीयते स तत् षत्वं निर्बाधं भविष्यति इति कृत्वा अयं दोषो नास्ति यदि प्रत्ययभिन्नस्य विसर्गस्य षत्वं भवति इति अर्थः यदि अप्रत्ययस्य इत्यस्य तत्र क्रियेत तर्हि। एवं खलु? तर्हि अग्रे कथयति, कविभिः कृतमित्यादौ, तर्हि तदेव पूर्वं यद् अस्माभिः कविभिः कृतम् इत्यत्र षत्ववारणाय प्रत्ययावयवत्वम् इति वक्तव्यम्। तर्हि तत्र कविभिः कृतम् इत्यस्य का गतिः भविष्यति? एवं खलु? तत्र कथयन्नस्ति, कविभिः कृतम् इत्यादौ षत्ववारणाय प्रत्यय अवयवभिन्नस्य इत्येव व्याख्यातुम् उचितत्वात् इति। तत्र षत्वं वारणीयं चेत् तर्हि एवं रीत्या व्याख्यानं कर्तव्यं। किं? प्रत्ययावयवभिन्नस्य, यथा अस्माभिः पूर्वं समाहितं कविभिः कृतम् इत्यत्र कुतः षत्वं न भवति, एवं रीत्या व्याख्याने स्वीकृते। समीचीनम्। तर्हि एतावता किम् आयातम्? एतावता उभयथापि व्याख्यानं कर्तुं शक्यते। कस्य? अप्रत्ययस्य इत्यस्य। चतुष्कृतम् इत्यत्र इदुपधस्य इत्यस्य नित्यतया षत्वं भवतु, एतदर्थं प्रत्ययावयवभिन्नस्य विसर्गस्य इति अप्रत्ययस्य व्याख्यानं कर्तव्यं। समीचीनम्। कविभिः कृतम् इत्यत्र षत्वं प्राप्तं न भवतु, एतदर्थं प्रत्ययभिन्नस्य, नैव पुनः वदामि, चतुष्कपाल इत्यादिषु नित्यतया षत्वं भवतु, एतदर्थं प्रत्ययभिन्नस्य इत्येव व्याख्यानं कर्तव्यं। कविभिः कृतम् इत्यादौ षत्ववारणाय प्रत्ययावयवभिन्नस्य इति व्याख्यानं कर्तव्यम् इति एतावता लब्धं वर्तते। नाम प्रकारद्वयेनापि व्याख्यानं शक्यते लक्ष्यानुरोधेन इति एतावता अस्माभिः अवगम्यमानं वर्तते। समीचीनम्। अग्रे पश्यामः। कथयति, चतुःशब्दस्तु अव्युत्पन्न एव। अतः प्रत्यय अवयवभिन्नस्य पर्युदासस्तत्र न भवति। तत्र उच्यते, अग्रिमेण विवरणेन इदानीं किम् उच्यमानमस्ति? भोः, प्रत्ययभिन्नस्य इति व्याख्यानं नापेक्षितं,
डबल् डबल् व्याख्यानम् उभयथापि व्याख्यानं वयं न करिष्यामः। वयम् इदमेव वदिष्यामः, किं प्रत्ययावयवभिन्नस्य इत्येव वदिष्यामः। तर्हि पूर्वपक्षी पुनः कथयति, किं भोः, तर्हि चतुष्कृतम् इत्यत्र नित्यतया षत्वं कुतः? यतः तत्रापि चतुर् इत्यत्र विद्यमानः, नाम रेफात् लभ्यते यः विसर्गः, सः विसर्गः तत्र चतुर् इति शब्दस्य एव अस्ति खलु। नाम प्रत्ययस्य एव सः विसर्गः, सकाशादेव सः विसर्गः लब्धः वर्तते। अतः यदि प्रत्ययावयवभिन्नस्य इति कथयति तर्हि तु तत्र षत्वेन भाव्यं खलु। तर्हि तत्र का गतिः? यदि भवान् इदं कथयति, किं यत् प्रत्ययावयवभिन्नस्य इत्येव व्याख्यातुम् उचितत्वात्, तर्हि मया चतुष्कपाल इत्यत्र षत्वस्य अप्राप्तिविषये यः विषयः उत्थापितः तस्य किं समाधानम् इति कथयतु। तर्हि तत्र उच्यते, समाधानम् उच्यते। तत्र कथयति, चतुःशब्दस्तु अव्युत्पन्न एव, सः व्युत्पन्नः नास्ति। अतः एव प्रत्यय अवयवभिन्नस्य इति पर्युदासः अपि तत्र न भवति। नाम सः पर्युदासो नाम निषेधः, नाम सः निषेधोऽपि तत्र न प्रवर्तते। तर्हि पूर्वपक्षी अत्र शङ्कां करोति, किं भोः, मया अधुनैव उक्तं खलु, चतेरुरन् इति उक्तं खलु। उणादिसूत्रं भवतः पुरतः उपस्थापितं खलु। इति चेत् तिष्ठतु समग्रं शृणोतु। अग्रे उच्यते, चतुष्पाद्भ्यो ढञ् इत्यादि निर्देशबलेन चतुष्शब्दे अव्युत्पत्तिपक्षस्यैव अङ्गीकार्यत्वात् इति। शृणोतु तर्हि, भोः, आचार्यस्य सूत्रकारस्य सूत्रमस्ति, किं चतुष्पाद्भ्यो ढञ् अग्रे पठिष्यते, तद्धितेषु पठिष्यते। तेन तत्र आचार्येण स्वयं चतुष्पाद्भ्यः इति प्रयोगः कृतः। यदि अत्र षत्वमेव न स्यात्, चतेरुरन् इति तस्य तत्र प्रत्ययम् उक्त्वा प्रत्ययावयवत्वं तस्य उच्येत विसर्गस्य, तर्हि आचार्यः अपि चतुष्पाद्भ्यः इति प्रयोगं न करोति स्म। सः किं कृतवान्? तर्हि किं करोति स्म सः चतुष्पाद्भ्यः इति विसर्गं वा उपद्मानीयं वा कथयति स्म। परन्तु तथा कृतवान् वा सः? न, सः चतुष्पाद्भ्यः इत्येव कथयति। तेन षत्वं विहितं वर्तते तत्र। तर्हि तस्य व्यवहारेण अथवा तस्य एतेन प्रयोगेण तत्र ज्ञायते यत् चतुर् इति शब्दः अव्युत्पन्नः एव, तस्य अव्युत्पत्तिपक्षः एव आश्रयणीयः इति। षत्वविषये तस्य अव्युत्पत्तिपक्षः एव स्वीकर्तव्यः, व्युत्पत्तिपक्षः न स्वीकर्तव्यः। यतः उणादीनां विषये तु पक्षद्वयम् अस्ति इति अस्माभिः पूर्वं पठितमेव, एवं खलु। पुमः खय्यं परे इत्यत्र उणादीनां पक्षद्वयमस्ति, उणादयः व्युत्पन्नानि प्रातिपदिकानि इति, उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति। वयं षत्वप्रसङ्गे प्रकृते चतुर् इति शब्दं चतुष्पाद्भ्योढ इति सूत्रकारस्य प्रयोगं पुरस्कृत्य अव्युत्पन्नमेव स्वीकुर्मः। अव्युत्पत्तिपक्षः एव तस्य अत्र अङ्गीकर्तव्यः, अत एव तत्र षत्वं भविष्यति। अत एव च अपेक्षितं रूपं चतुष्कपाल इति लप्स्यते, सेत्स्यति, अन्यथा कष्टम् इति तत्र उच्यते। एवं खलु। तर्हि सन्ति विशिष्टाः विचाराः। आरम्भात् यदि जागरूकतया अत्र श्रुतं तर्हि अत्रैव अवगतं भविष्यति सर्वं। परन्तु नापि अवगतं चेत् मूलस्य स्पष्टता अस्ति, पर्याप्तं। गच्छता कालेन स्वतः एव एते विषयाः तत्र प्रज्ञासामर्थ्यवर्धनेन इतोपि स्वयमेव एते विषयाः स्फुटाः भविष्यन्ति। एवं किल। अग्रे इतोपि कश्चन विशेषः उच्यमानः वर्तते, नाम चतुष्कपाल इति शब्दविषयेन, परन्तु शब्दान्तरविषये कथयति। पश्यन्तु, व्याख्याता उत्तमः विचारः अस्ति। पश्यन्तु, द्विनामा त्रिनामा च कश्चित्
नाम कश्चन वर्तते, तस्य नाम अस्ति द्विः अथवा त्रिः इत्येव नाम वर्तते कस्यचित्। कथयति द्विः करोति, त्रिः करोति। अत्रापि न षत्वं, कुतः? कृत्वोऽर्थे अवृत्तेः। नाम प्रकृते द्विः इति कस्यचित् नाम वर्तते। द्विशब्दात् सुप्रत्ययः सस्य ऋत्वे विसर्गे सति द्विः सिद्धं। त्रिशब्दात् सुप्रत्ययः सस्य ऋत्वे विसर्गे सति त्रिः सिद्धं। प्रकृतकृत्वोऽर्थः नास्ति। कृत्वोऽर्थः नास्ति इति कृत्वा प्रकृते द्विः त्रिः इति संज्ञाशब्दौ यौ वर्तेते तयोः योऽयं विसर्गः तस्य षत्वं न भवति। द्विः करोति अर्थात् द्विः कश्चन वर्तते, सः करोति इत्यर्थः। त्रिः करोति, त्रिः कश्चन वर्तते, सः करोति इत्यर्थः। एवं खलु? आम्, द्विः कः, त्रिः कः, तदर्थं तु ऐतिह्यं द्रष्टव्यम्। समीचीनम्। अथवा व्याख्यात्रा कृता काचित् कल्पनापि एषा भवितुमर्हति, अथवा उद्ग्रन्थे भाष्यादिषु कश्चन एषः विचारः उक्तः अपि भवितुम् अर्हति। परन्तु विचारः तु युज्यते। यतः कस्यचित् द्विः इति नाम न भवितुमर्हति अथवा नास्ति एव एतावता इति कथं वा कोऽपि वक्तुं शक्नोति? सर्वज्ञः ईश्वरः कदाचित् वदेत् सर्वं क्षणाभ्यन्तरे कम्प्यूटर्वत् विचिन्त्य। एवं खलु? नास्तीति अथवा एतावता नासीदेव द्विनाम त्रिनाम वा, नाम द्विनाम, द्विः इति नाम यस्य सः द्विनाम, त्रिः इति नाम यस्य सः त्रिनाम, बहुव्रीहिः अस्ति, अग्रे पठिष्यते व्यवस्था। तथा चेत् प्रकृते व्यवस्था सेत्स्यति एव। नाम नास्ति इति वयं वक्तुं के? अतः एतादृशी कल्पना अयुक्ता इति तु वक्तुं न शक्यते। युक्तैव कश्चन भवितुमपि अर्हति, तस्य नाम एव द्विः इति स्यात् अथवा त्रिः स्यात्, भवतु नाम। एवञ्च एतावान् विषयः प्रकृते द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रगतः भवति। समीचीनम्। इदानीं वयम् अग्रिमस्य सूत्रस्य तत्र आरम्भं करिष्यामः। अग्रिमं सूत्रं भवति, तत्र भवन्तः अष्टाध्यायीं पश्यन्ति चेत् साक्षात् ईसुसो सामर्थ्ये नैव द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रानन्तरं तु इदं सूत्रं नास्ति, एवं खलु? त्रिचत्वारिंशं सूत्रं भवति ईसुसो सामर्थ्ये। इदं तु नैव तदनन्तरमेव अस्ति, सत्यं सत्यं। चतुश्चत्वारिंशं सूत्रं भवति ईसुसो सामर्थ्ये, त्रिचत्वारिंशं भवति द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति। समीचीनं। द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रसमनन्तरमेव इदं सूत्रं वर्तते। किम्? ईसुसो सामर्थ्ये इति। समीचीनं। तस्य पदच्छेदः द्रष्टव्यः। ईसुसोः इति एकं पदं वर्तते, षष्ठीविभक्तेः द्विवचनान्तम् इदं पदं भवति। सामर्थ्ये इति सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र ईसुसोः इत्यत्र विग्रहः कथमिति चेत् इश्च उश्च ईसुसौ तयोः ईसुसोः इति। सामर्थ्य इत्यत्र सप्तम्यन्तं वर्तते। सामर्थ्यं नाम किं तदग्रे स्पष्टीभविष्यति, वक्ष्यते। सम्यक्। प्रथमावृत्तौ वा प्रकृते लघुसिद्धान्तकौमुद्यां वा समर्थः पदविधिः इति सूत्रस्य ईषद्वा भवतां यदि प्राक्तनः श्रवणसंस्कारः अस्ति अथवा किञ्चित् वा तस्य श्रवणं यदि पूर्वम् अस्ति तर्हि विषयः अत्र इतोपि स्पष्टः भविष्यति, अन्यथा अपि भविष्यति, चिन्ता मास्तु।
अतः वयम् अग्रे इदानीं शृणुमः, सूत्रार्थम् आदौ प्राप्नुमः, कथं सूत्रार्थः लभ्यते। तत्र कथयति व्याख्याता इणः शः इत्यतः श इति अनुवर्तते। श इति कुप्वोरिति, नाम कुप्वोः कप्वौ च इत्यस्मात् कुप्वोः इति विसर्जनीयस्य इति, नाम विसर्जनीयस्य सः इत्यस्मात् विसर्जनीयस्य इति, तिरसोऽन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इति च अनुवर्तते। संहितायाम् इत्यस्य तु अधिकारः अत्र सर्वत्रापि अस्ति इति पूर्वम् उक्तमेव। एवं किल। तत्र तृतीयः पादः खलु एषः, तत्र तयोर्व्यावचि-संहितायाम् इति खलु। 8344 क्षणमेकम्। संहितायाम् इति लभ्यते। अस्तु, भवतु। तदाह किमाह सूत्रार्थं कथयति पश्यन्तु। सूत्रार्थे अवधानं कुर्वन्तु। इसुसोर्विसर्गस्येति पठामः मूले। इसुसोः विसर्गस्य शः स्यात्, विकल्पेन स्यात्। कदा? कुप्वोः, नाम कवर्गः पवर्गो वा यदा परतः भवति तदा इत्युच्यते। एवं खलु। अतः तत्र उदाह्रियते। आदौ इसः विसर्गस्य उदाहरणं प्रदास्यते, ततः परम् उसः विसर्गस्य विकल्पेन षत्वस्य उदाहरणं प्रदास्यते। सर्पिष्करोति इति। तर्हि तत्र सर्पिष्करोति, सर्पिः इति एकं पदं, करोति इति अपरं पदम्। अतः सर्पिः इत्यस्य यः विसर्गः, तस्य विसर्गस्य विकल्पेन षत्वं भवति एकस्मिन् पक्षे। सर्पिष्करोति इति अपरत्र सर्पिः करोति इति च सिद्धं भवति। समीचीनम्। अतः रूपं सिद्धम्। अग्रिमम् उस् इत्यस्य उदाहरणं धनुष्करोति, धनुः करोति, एवं रीत्या विकल्पेन तत्रापि। इसन्तम् उसन्तं च कथं तद्द्रष्टव्यम्। सर्पिस् इत्यत्र सर्पिः इत्यत्र मूलशब्दः भवति सर्पिस् इति। तस्य अन्ते किं श्रूयते? इस्। अतः तस्य इस् इत्यस्य वर्तते यः सकारः, तस्य रुत्वं भवति, तस्य रेफस्य विसर्गः लभ्यते। खरवसानयोर्विसर्जनीयः। अतः उच्यते इसुसोः, नाम इसः विसर्गः एषः। समीचीनम्। एवमेव धनुः इत्यत्र मूलशब्दः कः? धनुस्। तस्य यः सकारः, तस्य सकारस्य रुत्वं, ततः रेफः आयाति, रेफस्य च विसर्गः भवति, तस्य षत्वं धनुष्करोति इति सिद्धं भवति। एवं खलु। विकल्पेन भवति, अतः पक्षे विसर्गोऽपि श्रूयते इति। सम्यक्। अग्रे उच्यते। अपि च अत्र इदमपि अवधानं कर्तव्यम्। अत्र सामर्थ्यम् अस्ति। सामर्थ्यं किं तत् सद्यः न उक्तं वर्तते, तद्विषये आगमिष्यति, प्रत्युदाहरणे चर्चा भविष्यति, अथवा ग्रन्थे वक्ष्यते, पूर्णतया स्पष्टता भविष्यति। अत्र सूक्ष्मः विचारः, महाञ्च विचारः वर्तते, परन्तु सरलः अस्ति, अवधानेन यदि श्रोष्यते तर्हि। सद्यः अत्र सामर्थ्यमस्ति इति चिन्तयन्तु। सामर्थ्यं किं भवति, कथं च अत्र वर्तते सामर्थ्यं, तत्सर्वम् अग्रे वक्ष्यते। अस्तु, उदाहरणानि सिद्धानि। इदानीं व्याख्यातारम् अनुसरामः। किं कथयति, कथम् अग्रिमेषु विचारेषु अस्मान् प्रवेशयन्नस्ति इति। तत्र कथयति, व्युत्पत्तिपक्षे अत्र विसर्गस्य
प्रत्ययावयवत्वात् इदुदुपधस्य इति अप्राप्तौ विभाषावचनम् इति। नाम मया तत्र सर्पिष्कुण्डिका इति रूपसाधनवेलायां कथितमासीत् खलु, तत्र इसि प्रत्ययः भवति, इस् इति प्रत्ययः। धनुष् इत्यत्र धन् इति धातोः उस् इति प्रत्ययः, सर्पिस् इत्यत्र सृप् इति धातोः इस् इति प्रत्ययः, सः औणादिकः प्रत्ययः भवति। एवं खलु, तदेव कथयति व्युत्पत्तिपक्षे, नाम व्युत्पत्तिपक्षे प्रकृते अत्र नाम उदाहरणद्वयेपि, उपरि यद् उदाहरणद्वयम् अस्माभिः चर्चितम्। अथवा यः इस् एषः भवति अथवा यः उस् एषः भवति, एषः प्रत्ययविशेषः वस्तुतः, औणादिकप्रत्ययः एषः। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, अतः एव तदन्तः शब्दः सर्पिस् इति गृहीतः। अतः एव च तदन्तः अर्थात् उसन्तः शब्दः धनुस् इति गृहीतः, वा न वा? तदेव कथयति व्युत्पत्तिपक्षे, नाम व्युत्पत्तिपक्षः कस्य? उणादिप्रत्ययस्य अथवा उणादीनां प्रत्ययानाम्। उणादयः व्युत्पन्नानि प्रातिपदिकानि इति पक्षे विसर्गस्य, नाम अत्र सर्पिः धनुः, अनयोः यः विसर्गः अस्ति सः विसर्गः प्रत्ययस्य अवयवभूतः वर्तते। अतः तत्र उच्यते प्रत्ययावयवत्वात् इदुदुपधस्य इति अप्राप्तौ विभाषावचनम्। अप्राप्तविभाषा भवति एषा अपि। इदुदुपधस्य इत्यनेन न प्राप्यते, कुतः? यतः विसर्गस्य सकाशात् लब्धः एषः प्रत्ययस्य सकाशात् लब्धः एषः विसर्गः, अतः समीचीनम्। अतः तेन न भवति स्म षत्वम्, अतः एतेन अप्राप्तं षत्वम् अत्र विकल्प्यते, अतः अप्राप्तविभाषा एषा भवति। कथयति षत्वाभावपक्षे कुप्वोः इति जिह्वामूलीयविसर्गौ। यस्मिन् पक्षे षत्वं न भवति तत्र कुप्वोः कप्वौ च इत्यस्य कृते अनुमतिः अस्ति, भोः आगच्छतु। अतः पक्षे रूपद्वयं भवति, सर्पिः करोति इति जिह्वामूलीययुक्तं रूपं, सर्पिः करोति इति विसर्गयुक्तं च रूपम् इत्यर्थः। सम्यक्। ततः धनुष्करोति इति, एवं किल? तत्रापि तत् कथयति धनुष्करोति इत्यत्राप्येवं, नाम तत्रापि एवमेव अवगन्तव्यम् इति। समीचीनम्। इदानीम् अग्रे अत्र सामर्थ्यविषयः चर्चनीयः वर्तते। एतावता तु उदाहरणानि उक्तानि। उदाहरणानि अपि यानि अस्माभिः स्वीकृतानि, तत्र वाक्यमेव स्वीकृतं वर्तते वस्तुतः। सर्पिः करोति वाक्यम् अस्ति एतत्, नाम घृतं करोति, अर्थात् घृतस्य निर्माणं करोति, किमपि कर्ता अध्याहार्यः देवदत्तः सर्पिः करोति इति, घृतं करोति इति, खलु? तक्षा धनुः करोति, काष्ठसम्बद्धिकार्यं यः करोति सः कः? तक्षा इति, तक्षं शब्दः भवति। तक्षा धनुः करोति। एवं रीत्या वाक्यम् अस्माभिः वाक्यस्य अंशः अथवा वाक्यमेव एतत् एकतिङ् वाक्यम् इति उच्यते वैयाकरणैः। अतः इदं वाक्यमेव। अतः प्रकृते सामर्थ्यम् अस्ति, अतः कृत्वा एव अस्य सूत्रस्य प्रवर्तना जाता। इदानीं सामर्थ्यविषये अत्र किञ्चित् मया उच्यते, ततः परमेव अत्र व्याख्या प्रवेष्टव्या भविष्यति। अन्यथा व्याख्यायाः विषयाः इदं प्रथमतया ये अत्रत्यं विषयं शृण्वन्तः सन्ति तेषां कृते कदाचित् क्लिष्टाः स्युः, अपि च मूले यः विषयः उक्तः अस्ति तस्य अवगमनम् अपि कदाचित् क्लेशकरं स्यात्। एवं खलु? तत्र सामर्थ्यं, समर्थस्य भावः सामर्थ्यम् इत्युच्यते। समर्थः नाम शक्तः, योग्यतायुक्तः।
तत्र द्विविधं भवति सामर्थ्यम्। एकं सामर्थ्यम् उच्यते एकार्थीभावसामर्थ्यम्, अपरं सामर्थ्यमुच्यते व्यपेक्षासामर्थ्यम्। एवं खलु? एकार्थीभावसामर्थ्यम् अर्थात् एकस्य अर्थस्य एव यत्र निर्माणं भवति, अथवा एकस्य अर्थस्य निर्माणार्थं द्वयोः पदयोः मध्ये किञ्चन काचित् विशिष्टा शक्तिः अथवा विशिष्टा योग्यता या भवति, तत्सामर्थ्यम् एकार्थीभावसामर्थ्यं भवति। यथा उदाहरणाय राजपुरुषः इति श्रवणेन किम् अवगम्यते? कश्चन पुरुषः, राजसम्बन्धी कश्चन पुरुषः, कश्चन राजा, तस्य अयं पुरुषः, सेवकः इत्यादिः कश्चन। एवं खलु? तर्हि तत्र वाक्यम् इत्थं भवति, राज्ञः पुरुषः। वाक्ये पदद्वयस्यापि भिन्नः भिन्नः अर्थः भवति। राज्ञः अर्थात् कश्चन राजा, तस्य, पुरुषः नाम तस्य राज्ञः कश्चन पुरुषः। यदा तु समासः क्रियते तदा कश्चन एकः एव अर्थः अस्माभिः बुध्यते। अयं कश्चन पुरुषः, अयं राजसम्बन्धी पुरुषः। राजपुरुषः इत्यनेन अस्माभिः राजा इत्यर्थोऽपि पुरुषः इत्यर्थोऽपि गृह्यते इति नास्ति। एवं खलु? अतः तत्र राज्ञः पुरुषः इति द्वयोः पदयोः मध्ये एकस्य अर्थस्य कथनाय विशिष्टा काचित् योग्यता या अपेक्षिता भवति, सा अस्ति। नाम कश्चन विशिष्टः सम्बन्धः, कश्चन विशिष्टः तत्र अपेक्षाभावः, सः सम्बन्धः अथवा सा योग्यता, तत्र सामर्थ्यम् उच्यते। तत्सामर्थ्यकारणेन एव प्रकृते कस्यचित् एकस्य अर्थस्य प्रकटनं भवितुम् अर्हति राजपुरुषः। एतादृश एकार्थीभावः तत्रैव प्राप्तुं शक्यते यत्र एकार्थीभावाख्यं सामर्थ्यं भवति द्वयोः पदयोः मध्ये, अथवा एकार्थं वक्तुम् एकस्य अर्थस्य प्रतिपादनाय यत्र द्वयोः पदयोः विशिष्टं किञ्चन सामर्थ्यं भवति, तत्सामर्थ्यम् एकार्थीभावसामर्थ्यम्, अथवा एकस्य द्वाभ्यां पदाभ्यां कस्यचित् एकस्य अर्थस्य निर्माणं वा प्रकटनं वा बोधो वा जायते, तत्सामर्थ्यम् एकार्थीभावसामर्थ्यं भवति इति संक्षेपेण अत्र उक्तम्। अस्मिन् विषये वयं समासप्रकरणस्य आरम्भे समर्थः पदविधिः इति सूत्रपठनवेलायां विस्तरेण श्रोष्यामः, पठिष्यामश्च। परन्तु प्रकृते इसुसो सामर्थ्ये इति सूत्रस्य अवगमनाय एतावान् विषयः अत्र अवश्यं श्रोतव्यः, ध्यातव्यश्च। द्वितीयं सामर्थ्यं व्यपेक्षासामर्थ्यं, विशिष्टा अपेक्षा व्यपेक्षा इति। व्यपेक्षासामर्थ्यं नाम पदेषु परस्परम् आकाङ्क्षा योग्यता सन्निधिवशात् यः सम्बन्धः भवति, परस्परं यः अन्वयः अर्थात् सम्बन्धः यः भवति, सः व्यपेक्षा इत्युच्यते। नाम सः सम्बन्धः नाम योग्यतावशात्, आकाङ्क्षावशात् अथवा सन्निधिवशात्, एवं खलु? तादृशः सम्बन्धः तत्र व्यपेक्षा इति उच्यते। यथा राज्ञः पुरुषः, देवदत्तः राज्ञः पुरुषः अस्ति। अत्र प्रतिपदं
वाक्ये यदा निवेशयामः तर्हि वाक्यस्य कश्चन अर्थः ज्ञातः भवति। कुतः? अत्र विद्यमानानि यानि पदानि वर्तन्ते तेषु पदेषु परस्परं कश्चन सम्बन्धः वर्तते योग्यतावशात्। सः सम्बन्धः सामर्थ्यवशात् अस्ति, तच्च सामर्थ्यं व्यपेक्षा इत्युच्यते। अतः एतावता अस्माभिः सामर्थ्यं द्विविधम्, एकार्थीभावसामर्थ्यं व्यपेक्षासामर्थ्यं च इति श्रुतम्। इतः अग्रे अस्माभिः व्याख्या प्रवेष्टव्या वर्तते। अग्रिमश्च विचारः एतत् सूत्रगतः कर्तव्यः वर्तते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। उक्तेषु विचारेषु भवन्तः चिन्तनं कृत्वा आगच्छन्ति चेत् तत्र अग्रे इतोपि स्पष्टता भविष्यति। ननु एकार्थीभावलक्षणम् इत्यतः व्याख्यामनुसृत्य अग्रिमे पाठे पठिष्यामः। मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च वैयाकरणसिद्धान्तकौमुद्याः विसर्गसन्धिप्रकरणस्य अयं षष्ठः पाठः सम्पन्नतां गतः।